श्रीवेदपुरुषाय नमः। श्रीसरस्वत्यै नमः। श्रीगणेशाय नमः। अथ षडङ्गन्यासः। हरिः ॐ मनो ज्योतिर्जुघतामाज्यस्य बृहस्पतिर्जन्यमिमन्दानो त्वादिष्टं यज्ञगो समिमन्दधातु विश्वे देवास इह मादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ। ॐ शिरसे स्वाहा। ॐ ऊर्ध्वानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविज्ञो सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै षट्। हरिः ॐ मर्माणि ते पर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तं पुरोर्परीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुं। हरिः ॐ विश्वतश्चक्षुरोतविश्वतो मुखो विश्वतो बाहुरोतविश्वतस्पात् सम्बाहुभ्यान्धमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोकेतनये मान आयुखि मानो गोघुमानो अश्वे खुरीरिखः मानो वीरान् रुद्रभामिनो बधीरे हविखमन्तः सदा मित्वा हवामहे। ॐ अस्त्राय फट्। अथ ध्यानं। ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीशङ्कराय नमो नमः। श्रीगणेशाय नमो नमः। अथ श्रीरुद्राष्टाध्यायी। हरिः ॐ गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री तिष्ठुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा काकुपशोचेभिः शम्यन्तु त्वा द्विपदाजाश्च दुःखपदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च षच्छन्दाः शोचेभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरे रथ्यो नरश्मिन्न जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योति खाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो जदन्ये कृण्वन्ति विदधे कुधीराः यदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्पत्न्यानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु तस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यद्परिगृहीतममृतेन सर्वं येन जत्न्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो गोखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगो सर्वमोतं प्रजानां तन्मे
मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मानुख्यान्ने नीयते भेषुभिर्वाजिन इव हृतप्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात्ता स भूमिगो सर्पतस्मृतवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगो सर्पञ्जतभूतं च भाव्यं उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातोऽध्यायश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् बहुतः संभृतं बृहदाज्यं पशुंश्चक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माद्यज्ञात् बहुतरेचः सामानि जत्निरे छन्दागुषि जत्निरे तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो जत्निरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः किप्रोक्षन् मुरुखं जातमग्रतः तेन देवा अयजन्त साध्यादिखयश्च जे जतपुरुखं यदधुः गतिधाभ्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमूरुवाद उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पद्याघोषोद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुष प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगो शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् जतपुरुषेण हविखा देवा जतन्यमतन्वत वसन्तो स्यासीदाद्यन्ग्रीक्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जत्यन्यन्तन्वाना अभजनन्मुरुखं वशुम् जतन्येन जतन्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त जत्र पूर्वे साध्याः सन्ति देवाः अध्यः संभृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविरधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्दमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तब्रुवन्न जस्त्वैवं ब्रह्मणो विद्यात् तस्य देवा आशन्वशे श्रीश्चते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं इष्णन्निखाणां मम इखाण सर्वलोकं वैखाण हरिः ॐ माशुः शेषानो बृखभो न भीमो घन घनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिष एकवीरः शतगो सेना अजयत् सकमिन्द्रः संक्रन्दनेनानिमिषेण जिष्णुना जतकारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सह ध्वञ्जोधो नर इखुहस्तेन वृषणा स इखुहस्तैः सनिखङ्गिभिर्वशे सगो स्रष्टा स युध इन्द्रो गणेन सगो श्रेष्ठजित् सोमपाबाहुषर्ध्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहा मित्रा अपबाधमानः प्रभञ्जन्तु सेनाः प्रम्रेणो जोधा जयन्नस्माकमेध्यवितारथानां बलविज्ञायश्च वीरः प्रवीरः सहस्वान्वादी सहमान उग्र
उग्रः अभिवीरो अभिसत्वासहो जाजैत्रमिन्द्ररथमातिष्ठ गोवित्ता गोत्रभिदङ्गोविदं वज्रबाहुञ्जयन्तमज्वप्रम्रेणन्तमोजसा इमगो स जाता अनुवीरायध्वमिन्द्रगो सखायो अनुसगो रभध्वम् अभिगोत्राणि सहसा गाहमानोदयोभिरः शतमन्योरिन्द्रः दुष्यवनः प्रेतनाखाडयुध्योऽस्माकगोसेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्र इन्द्रस्य वृषणो वरुणस्य राजन्य आदित्यानां मरुता गोषर्ध उग्रं महामनसां भुवनच्यवानां घोघो देवानां जयतामोदस्थात्त उद्धारेखाय मघवन्नायुधान्युत्सत्वनामामकानामनागुसे उद्वृत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तो घोखाः अस्माकमिन्द्रः समनेते खुद्वजे खस्माकञ्ज इखवस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखो अमीखाञ्चित्तं प्रतिलोभयन्ते गृहाणाङ्गान्युपुए परेः अभिप्रेहिर्निर्दह हित्सुशोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापतशरव्ये ब्रह्मसघोषिते गच्छामित्रान् प्रपद्यस्व मामीखान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतो उग्रावः सन्तु बाहवो नाधिख्या यथा सथ असौ जासेना मरुतः परेखामभ्यैति न ओजसा स्वर्धमाना ताङ्गो हततमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषेका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतो विश्वाः शर्म गच्छतो मर्माणि ते बर्मणाच्छादयामि सोमस्वाराजा प्रेतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जय हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधद्यज्ञपतावविहृतं पातजोतो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजते उदुतयञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावगचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावद्भर्जो आगतगोरथेन सूर्यत्वचा मध्वाजज्ञगो समञ्जाथे तं प्रज्ञाथायं वेनश्चितरं देवानां तं प्रज्ञाथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं वरेहि गदगुस्वर्विदं प्रतीचीनं व्रजनन्दो हसेधुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्प्यश्निगर्भाज्योतिर्जरायुरजसोऽभिमाने इममपागो सङ्गमे सूर्यस्य शिशुन्न विपरामतिभिरिहन्ति चितरं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्थस्थुखश्च न इडाभिर्विदथे शोषस्ति विश्वा नरः सविता देव एतो अपि यथा जुवानो मत्सथानो विश्वं जगदभिपितवे मनि
ईखा जदद्य कच्च पित्रहन्नोदगा अभिसूर्ज सर्पन्तादिन्द्रते वशे ताराणिर्विश्वादरे सतो ज्योतिक्रेदसि सूर्ज विश्वमाभासि रोचनम् तत्सूर्जस्य देवत्वं तन्माहित्वं मध्याकर्तोरविततगो संजभार जदेदायुक्तहरितः सधस्थाद्रात्रिवासस्तनुते मस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यरूपं क्रेणुते द्योरूपस्ते अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः संभरन्ते बर्मः असि सूर्यबलादित्यमः असि महस्ते सतो महिमा पनस्यते देवमः असि वर्षोर्जस्रवसामः असि सतरा देवमः असि मन्हादेवानामासुर्जः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षता वसो निजाते जजमान ओजसा प्रतिभागन्नादिधिमा अद्या देवा उदिता सूर्यस्य निरग्गो हसः विप्रेता निरवत्यात्ता तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धोः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोर पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुङ्गिरिः शन्तहस्तेभिभर्ह्यस्तवे शिवाङ्गिरित्रताङ्कुरु माहि गोसीः पुरुखं जगत्त शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदयक्ष्मगो सोमना असत्त अध्यवचदधिवक्ता प्रथमो दैव्याभिखग्ग अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यधराचिः परासुवा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनग्गो रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुहेड इमहे असौ जो व सर्वदिनीलग्रीव विलोहितः उतैनङ्गोपा अदृशन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे असोजे अस्य सत्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्ज्ञोर्ज्यम् जास्यते हस्त इखवः पराता भगवपप विजयन्दनुः कपर्दिनो विशल्यो बाणमा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वेणक्तु विश्वतः अथो ज इखोधिस्तवारे अस्मन्निधेहि तम् अवतत्यधनुष्वग्गो सहस्राक्षशते खोधे ऋषिर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो बधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो घोखुमानो अश्वेखुरीरिखः मानो बीनान् रुद्रभामिनो
बधीरे हविषमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शखपिञ्जराय त्विकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसभ्यो मशुनतां पतये नमो नमो सीमद्भ्यो नक्तञ्चर्भ्यो विक्रेन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्योऽस्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगोहातिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गित्सेभ्यो गित्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः श्रुत्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परेखीयसे च नमो वृद्धाय च शब्देते च नमोऽग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठ्याय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च पुण्याय च नमः सौभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वृजाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः
श्रवाय च प्रतिश्रवाय च नम आशुखेनाचाशुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च परूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमरेशाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुतियाय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः गोप्याय चावट्याय च नमो वेद्याय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किग्गोशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम ईरिण्याय च प्रभथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदज्याय च निवेक्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च ररस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुणमानाय चाभिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरीकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षीणतकेभ्यो नम आनिरेहतेभ्यः द्रापे अन्धसस्पते दारिद्र्यनीललोहित आसां प्रजानामेखां पशूनां माभेर्मारुङ्मोचनः किञ्चन ममत्ता इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिः यथा शमसद्विपदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनोः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजीतयानो मृडजीवसे परिणो रुद्रस्य हेतृपेणक्तु परित्वेक्षस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तन्मुख्वमीढ्वस्तोकायतनयाय मृड मीढुष्टम शिवतम शिवो नः सुमना भव परमेऽप्यक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रव्यलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगोहेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाग्रेधि असङ्ख्याता सहस्राणि जेरुद्रा अधिभूम्यां तेखागु सहस्रयोजने वधन्वानि तन्वसि अस्मिन् महत्यर्णवेन्दरिक्षे भवा अधितेखागु सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठादिवगोर्द्रा उपश्रिताः तेखागु सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठाः शर्वा अधः क्षमाचराः तेखागु सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे
ते कुशक्पिञ्जरानीलग्रीवाब्बिलोहिताः ते खागुंसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयोऽभिषिखासः कप्रतिनः ते खागुंसहस्रयोजने वधन्वानि तन्मसि ये पथां पथि रक्षय ऐलवृदा आयुर्युधः ते खागुंसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रेगाहस्तानि खङ्गिणः ते खागुंसहस्रयोजने वधन्वानि तन्मसि येन्ने खुवि विध्यन्ति पात्रे खुपिवतो जनान्ना ते खागुंसहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुंसदिशो रुद्राव्यतस्थिरे ते खागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु द्रेभ्यो जे दिविजे खाम्बरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो दशनो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खाम्पात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो दशनो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो दशनो द्वेष्टितमेखाञ्जम्भे दद्मः हरिः ॐ माभयगो सोमव्रते तव मनस्तनूको बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वा हैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमज्जवदेवं त्र्यम्बकं मा जथानोपस्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाय यात्त भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम् सुखं मेखाय मेक्ष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मोजवतोतिः अवततधन्वापि नाकावसः कृत्तिवाचा अहिगोसन्नः शिवोतिः त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं यद्देवेकु त्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु माहि गोसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सा सहवाश्चाभियुग्वा च विक्षिपः स्वाहा अग्निगो हृदयेन शनिगो हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना शर्मं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परेशव्येनोग्रं देवं वानिष्ठुना वासिष्ठहनुः शृङ्गे निकोशाभ्याम् उग्नल्लोहितेन मित्रगुंसौ प्रत्येन रुद्रन्दौर्प्रत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगोरुद्रस्यान्तः पार्श्व्यं महादेवस्य च कृच्छर्पस्य वानिष्ठुः पाशुपतेः पुरी तत्त लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा
स्थभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा पियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निखकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागु स्वाहा हरिः ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसेतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रोतिश्च मे ज्योतिश्च मे स्वश्च मे जतन्येन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मानश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बालञ्च मे जतन्येन कल्पन्तां ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थिरि च मे परोगोखे च मे शरीराणि च म आयुश्च मे जरा च मे जतन्येन कल्पन्तां ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बरेखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जतन्येन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जतन्येन कल्पन्तां प्रेतं च मे प्रेतं च मे यक्ष्मं च मे नामायच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नामितरं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदीनं च मे जतन्येन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे लयश्च मे जतन्येन कल्पन्तां शञ्च मे मायश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भागश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वासीयश्च मे जशश्च मे जतन्येन कल्पन्तां ऊर्ध्श्च मे सूद्रेता च मे पायश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे क्रेखिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे जतन्येन कल्पन्तां रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षेतं च मे नं च मे क्षुच मे जतन्येन कल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथियं च म ऋद्धं च म ऋद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मातिश्च मे सुमातिश्च मे जतन्येन कल्पन्तां व्रीहायश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मशूराश्च मे जतन्येन कल्पन्तां
अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे जदन्येन कल्पन्ताम् अग्निश्च म आपश्च मे विरोधश्च म ओषधयश्च मे कृष्टपचयाश्च मे कृष्टपचयाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे तदन्येन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिया च मे गतिश्च मे जदन्येन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदन्येन कल्पन्ताम् वितरश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदन्येन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदन्येन कल्पन्ताम् अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदन्येन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निखकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जदन्येन कल्पन्ताम् शुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवने च मे पूताभृश्च म आधवनीयश्च मे वेदिश्च मे बरेहिश्च मे बभ्रेथश्च मे स्वगाकारश्च मे जदन्येन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे कुलयः शक्वरयो देशश्च मे जदन्येन कल्पन्ताम् व्रतञ्च मे वृत्तिश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वष्ठी वे बृहद्रथन्तरे च मे जदन्येन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जदन्येन कल्पन्ताम् चतुरश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादशश्च मे षोडश च मे षोडशश्च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खर्त्रिंशच्च मे खर्त्रिंशच्च मे चत्वारि
चतुश्चत्वारिगो षट्चमे चत्वारिगो षट्चमे चतुश्चत्वारिगो षट्चमे चतुश्चत्वारिगो षट्चमे अष्टाचत्वारिगो षट्चमे त्र्येण कल्पन्ताम् त्रयाविष्टमे त्रयाविचमे द्वितीयवार्चमे द्वितीयोहि च मे पञ्चाविष्टमे पञ्चाविचमे त्रिवर्षमे त्रिवर्षा च मे तुर्जवार्चमे तुर्जौहि च मे चतुर्येण कल्पन्ताम् पष्ठवार्चमे पष्ठौहि च म उक्षा च मे बसा च म रेखभश्च मे देह च मे नड्वाश्च मे धेनुश्च मे चतुर्येण कल्पन्ताम् बाजाय स्वाहा प्रसवाय स्वाहा पेजाय स्वाहा घृतवे स्वाहा बसवे स्वाहा अर्पतये स्वाहा ने मुग्धाय स्वाहा मुग्धाय पैनगो शेनाय स्वाहा पिनगो शेन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्यापतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते नान्मित्राय जन्तासि जमन ऊर्जे त्वा वृष्ट्यै त्वा प्रजानां त्वाधिपत्याय आयुर्जतन्येन कल्पतान् प्राणोजतन्येन कल्पतान् चक्षुर्जतन्येन कल्पता गोश्रोत्रं जतन्येन कल्पतान् वाग्यतन्येन कल्पतान् मनोजतन्येन कल्पताम् आत्मा जतन्येन कल्पताम् ब्रह्मा जतन्येन कल्पतान् ज्योतिर्जतन्येन कल्पता गोस्वर्जतन्येन कल्पतान् पृष्ठं जतन्येन कल्पतान् जतन्यो जतन्येन कल्पताम् स्तोमश्च जाजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा आगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा हरिः ॐ रेचं वाचं प्रपद्ये मनोजजोः प्रपद्ये सामप्रालं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाते त्रीणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कयानशिद्र आभुवदोति सदा वृधः सखा कया शचिष्ठया प्रेता कस्वा सत्यो बादानां मग्गो हिष्टो मत्सदन्धसः दृढा चेदारुजे वसो अभिगुणः सखीनामविता चरित्रेणां शतं भवास्योतिभिः कया त्वन्न ओत्याभिप्रमन्दसे बेखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजते शन्नो अस्तो द्विपदे शञ्जादुपदे शन्नो मित्रः शं वरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः भवता गोशन्नस्तवतो सोर्जः शन्नः कानिक्रतद्देवः पर्जन्यो अभिवरेखातो अहानिशं भवन्तो नः शग्नोरात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवता ममोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्रापूखणा वाजसादौ शमिन्द्रा सोमासोविताय संयोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिश्रवन्तु नः स्योना पृथिवीनो भवान् निक्षरा निवेशनी गच्छानः शर्म सप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातना महीरणाय तक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोदस्य क्षयाय जिन्वथ आपो जनयथा जनः यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि त्रिते त्रिगोहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याः
मित्राहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे त्रेते दृग्गो हमाजोक्ते सन्दृशिदिव्या संजयोक्ते सन्दृशिदिव्यासं नमस्ते हरसे शोचिखे नमस्ते अस्वर्चिखे अन्यास्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यग्गो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन् नमस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयन् कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् वेष्टिजञ्च वयन् विह्मः तच्चक्षुर्देव हितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ वयः पृथिव्यां वय ओषधि गोपयो दिव्यन्तरिक्षे वयोधाः पयस्वतीः प्रदिशः सन्तु महजम् ॐ विष्णोरराटमसि विष्णोः स्नपत्रेस्थो विष्णोः स्योरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता ऋत्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि घोषैः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि परासुव चतुर्भद्रन्तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेषां वा एकवेदानागुरसो यत्साम सर्वेषामे वैनमे तद्वेदानागोरसेनाभिषिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्करमहारुद्रः प्रीयतां नमः श्री शाम्ब सदाशिवार्पणमस्तु।